हरिः ओम नारायण। दपरम नाम्नाम् अर्थनिर्णयः। नामानि प्रयुञ्जामः कथम् एकस्य नाम्नः निश्चितार्थे प्रयोगः। नाम्ना अर्थस्य कः अंशः गृह्यते इति, कम अंशम् उद्दिश्य नाम प्रयोगः इति। तत्र गौः इति एकं नाम, तस्य अर्थः गौः पशुः, दृश्यमानः पशुः। किन्तु तत्र गोत्वजादौ गौ शब्द प्रयोगो वा अथवा गौः इति आकृत्य, विशेष आकृत्य यः पशुः दृष्टः तस्याम् आकृतौ वा गो शब्द प्रयोगः। आकृतिः या काचित् आकृतिर्भवति तस्य लक्षणम् अग्रे आगच्छति। आकृतिः जादिलिङ्गाख्या इति। अथवा गौः व्यक्तिः, व्यक्तौ गो शब्द प्रयोगो वा। अयं गौः इयं गौः इत्यादि उक्ते तत्र व्यक्तौ एव भवति वा, आकृतौ भवति वा, जातौ भवति वा इति विचारः। तत्र प्रथमं पूर्वपक्षसूत्रं पदार्थनिरूपणम् एवं भवति इति। व्यक्तिवादी पूर्वपक्षी अत्र व्यक्त्याकृतिजादिसन्निधौ उपचारात् संशयः व्यक्ति आकृति जाति सन्निधौ उपचाराद प्रयोगाद संशयः। पदार्थ ज्ञाने संशयः। पदेन कः अर्थः गृह्यते इति संशयः इत्यर्थः। तत्र व्यक्तिरित्युक्ते गुणविशेषाश्रयः मूर्तिः आकारविशेषः। यथा मनुष्यत्वयुक्त मनुष्यः कश्चन आकारविशेषः। व्यक्तयः परस्परं भिद्यन्ते। एकः व्यक्तिः अन्यः न भवति। इतः परस्पर भेदः व्यक्तौ दृष्टः, व्यक्तिषु दृष्टः। एवं तेषां व्यक्तीनां आकृतीनां जातीनां च सन्निधौ। सन्निधि इत्युक्ते अविनाभाववृत्तौ परस्पर सम्बन्धेनैव स्थितौ सन्निधिरस्ति तेषाम्। एकत्र एव एकस्मिन् व्यक्तौ एव आकृतिरपि दृश्यते, जातिरपि दृश्यते। व्यक्तौ एव भवति सर्वम्। अतः आकृतिः आकृतिदृष्ट्या शब्दप्रयोगो वा, जातिदृष्ट्या शब्दप्रयोगो वा, अथवा केवलं व्यक्तिदृष्ट्या शब्दप्रयोगो वा इति अनिश्चयात् संशयः इति। उपचारात् प्रयोगदर्शनात् संशयः इति पूर्वपक्षः। अनन्तरं पूर्वपक्षिणा एव उच्यते, तत्र कारणमुच्यते अग्रिमसूत्रे।
या शब्द समूह त्याग परिग्रह संख्या वृद्धि उपचय वर्ण समास अनुबंधानां व्यक्तौ उपचाराद् व्यक्तिः। व्यक्तिरेव शब्दार्थ नाम्नातीनां व्यक्तिरेव अर्थः भवति इति। व्यक्तिरेव वाच्यः इति भवति। कुतः इत्युक्ते तेषां कारणमस्ति, एतत् सर्वं तथा अस्ति इति कारणतः। या शब्दः समूहः त्यागः परिग्रहः संख्या वृद्धि अपचय वर्णः समासः अनुबन्धः एतेषां व्यक्तौ उपचारात् व्यक्तौ प्रयोगदर्शनात् इत्यर्थः। यदि किं भवन्ति, प्रथमं या शब्दप्रभृतीनां व्यक्तौ उपचारात् इति प्रयोगः प्रथमम् एवं भवति। यथा या गौः तिष्ठति, या गौर्निषण्णा, या गौः विषाणा इति यत् शब्द तत् शब्द इत्यादि सर्वनाम्नां यथा प्रयोगः व्यक्तौ एव भवति, व्यक्ति अनुसारेण भवति। या गौः स्त्रीलिंगे एवं भवति, या गौः, या गौः तिष्ठति सा विषाणी अस्ति इति। तत्र या शब्द प्रयोगः इत्युक्ते यत् शब्द तत् शब्द प्रयोगः व्यक्तौ एव दृश्यते, व्यक्ति अनुसारेण भवति इति। एकः हेतुः। अतः व्यक्तिरेव अत्र पदवाच्यः, पदवाच्या भवति इति श्रीलिङ्गत्वेन स्वीक्रियते, व्यक्तिः पदवाच्या भवति। अनन्तरं समूहः। समूहः इत्युक्ते अत्र गवां समूहः इति वदामः। गवां समूहः इति भेदात् द्रव्य अभिधानं तत्र भेदेन उच्यते। गवां समूहः इति अनेकेषां व्यक्तीनामेव समूहः, व्यक्तीनां समूहः भवति। समूह शब्द प्रयोगोऽपि एवं दृश्यते। अतः समूह शब्देपि जाति अभिधायकत्वं नास्ति, आकृति अभिधानत्वमपि नास्ति। व्यक्तीनां समूहः इति वदामः। गवां समूहः बहुषु बहुवचनम् इति गवां समूहः इति व्यवहारः, षष्ठी बहुवचनेन गवां समूहः इति, तत्रापि तथा न दृश्यते। द्वितीयः हेतुः। तृतीयः त्यागः। त्यागः इदानीम् एकः अपरस्मै गां ददाति। चैत्राय मैत्रः गां ददाति। त्यागं करोति, दानं करोति। कस्य दानं करोति? गोरेव दानं भवति। तत्र जातेः आकृतेः इति न, गोदानम् इत्येव उच्यते। अतः चैत्राय गां ददाति इत्यत्र त्यागशब्दस्य अर्थः व्यक्तौ एव दृश्यते। अतः द्रव्यस्य तादृशस्य त्यागः। तत्र जातेः आकृते वा त्यागः कुतो न भवति इत्युक्ते अमूर्तत्वात्। गोत्वदानम् इति कर्तुं न शक्यते। यद्यपि गवाम् अनेकेषां गवां समूहे वर्तते गोत्वं, किन्तु नित्यमपि व्यापी अपि अस्ति, तथापि गोत्वदानम् इति न भवति। गोर्दानं भवति, गोत्वदानम् इत्युक्ते दानमेव न भवति। अतः अमूर्तत्वात् तस्य दानं न। अतः गोदानेपि तथा दृश्यते इति तृतीयहेतुः। तर्हि पश्यन्ति, बहूनां हेतूनाम् अत्र एकत्रैव व्यपदेशः कृतः।
अन्यथा एकैकस्य पुनः चर्चा अभवत् चेत् तद् मास्तु इति न, एकत्र एव सर्वं सम्मिलितमस्ति संक्षेपकरणाय। त्यागः अनन्तरं परिग्रहः। गोदानानन्तरं यस्मै ब्राह्मणाय गोदानम् अभवत् स ब्राह्मणः किं करोति? परिग्रहं करोति। अतः परिग्रहः स्वत्वेन एव अभिसम्बन्धेन भवति। गोत्वस्य परिग्रहः इति न, गोरेव परिग्रहः। तत्रापि परिग्रहेपि एवं दृश्यते, तस्यापि भावः एवम् अस्ति। अनन्तरं संख्या। संख्याविषये 10 गावो 20 गावः इत्युक्ते 10 गावः व्यक्तौ एव भवन्ति। 10 संख्यायाः व्यक्तौ एव, जातौ न। जातिश्चेत् एका जातिर्भवति, जाति तु एका एव। अतः संख्याव्यपदेशश्च गवाम् अनेकत्वेन व्यक्तौ एव, अतः संख्यापि तथा। इदानीं वृद्धिः। अनन्तरं वृद्धिः कारणवतो द्रव्यस्य अवयवसंयोगः, अवयव उपचयः वृद्धिरित्युच्यते। किञ्चिदपि द्रव्यमस्ति, तस्य पुनः कारणसंयोगेन अवयवसंयोगः जातः। अवयवानां संयोगः एव कारणसंयोगः इत्युच्यते, तेन वृद्धिर्भवति। एवं अवर्धत मम गौः अवर्धत, गोजातिरवर्धत इति प्रयोगः न दृश्यते। अतः मम गौः इति तत्रापि वृद्धिविषयेपि एवमेव। तथैव ह्रासविषयेपि वक्तव्यम्। अनन्तरम् उपचयः। उपचयः इत्युक्ते तत्रापि उपचयस्तु तथैव भवति। उपचयः इत्युक्ते सम्बन्धः एव तत्र भवति। गोः सम्बन्धः, गवाम् उपचयः। मम गोशालायां 10 गावः सन्ति इति भवति। अनन्तरं यदि वृद्धिर्भवति चेत्, उपचयं करोति चेत् पुनः अधिकाः भवन्ति इति तदा वक्तुं शक्यते। उपचयेन अपि अपचयः इत्यपि अस्ति वा? अपचयः, अपचयः अस्ति। अपचयः इति ह्रासः, सत्यं। वृद्धि अनन्तरं ह्रासः, ह्रासस्थाने अपचयः, नाशः इति। उपचयश्चेत् वृद्धिरेव तद्भवति, अवयव उपचयः इति तस्यैव वृद्धिः। अतः अपचयः। किन्तु अन्यत्र उपचयः इत्यपि अस्ति इति भाति, भाष्ये द्रष्टव्यं भवति। तत्र भाष्ये तु एतेन उपचयोपि व्याख्यातः इति उपचयः स्वीकृतः। तथैव मया अत्र अस्माकं मूलपाठे किमस्ति? अपचयः इत्यस्ति। तदपि अस्तु, तदा ह्रासः इति भवति अपचयः। यथा वृद्धिः तद्विरुद्धं ह्रासः। मम गोः अपचयः इत्युक्ते नाशः, ह्रासः इति, तदस्तु। वर्णः। अनन्तरं वर्णः। शुक्ला मम गौः, कृष्णा मम गौः। एष प्रयोगः अपि तथैव वर्तते, व्यक्तौ एव। कपिला गौः इति द्रव्यगुणसम्बन्धेन तथा भवति, किन्तु सामान्ये चेत् जातौ तथा वक्तुं न शक्यते। शुक्ला गौः इति प्रयोगः जातौ न दृश्यते, अतः गोत्वमेव भवति। अनन्तरं समासः। समास शक्तस्य अर्थः गोहितं गोसुखम् इति द्रव्यस्य सुखादियोगो समासः। समासः इत्युक्ते सम्बन्धः इत्यर्थः। समासशब्दस्य अर्थः सम्बन्धः। व्याकरणे समासः तदेव भवति, सम्बन्धेन भवति। अत्र मया गोहितम् आचरितम्, गोसुखम्, गोसुखमेव मम सुखम् इति व्यवहारः भवति। गोसुखं कल्पयतु, गोहितं करोतु इत्यादि व्यवहारः समास भवति। समास इति तेन सम्बन्धेन भवति। अतः गोः हितम् इत्येव अर्थः। गोहितम् इत्यस्य गोः हितं
तस्य सम्बन्धेन भवति। एवं गोसुखं, गोः सुखं न गोजातेः सुखं, तत्र विवक्षा नास्ति। अनन्तरम् अन्ते अनुबन्धः, अनुबन्धानाम्, अनुबन्धः इत्युक्ते स्वरूपप्रजननसन्तानः अनुबन्धः, सन्तान उत्पत्तिः। गौः गाम् एव जनयति, गौः अश्वं न जनयति, तदा सन्तानसम्बन्धः। अतः जातेश्चेत् तथा वक्तुं न शक्यते, व्यक्तेरेव व्यक्तेर्जन्म दृश्यते। एवं अनुबन्धानां सन्तत्यादीनां सम्बन्धेन अपि व्यक्तौ एव शब्दार्थप्रयोगः इति युक्तं वक्तुम् इति पूर्वपक्ष अभिप्रायः। जातौ आकृतयातौ न भवति इति। अस्य प्रतिषेधः अनन्तरसूत्रे भवति। न तदनवस्थानात् अनवस्थानात् इत्युक्ते व्यभिचारात् इत्यर्थः। एतत् विस्तरेण दर्शितं पूर्वपक्षिणा। तेन किं चिन्तितम्, एतावन्तः उदाहरणानि सन्ति, एतावन्ति उदाहरणानि सन्ति, तत्सर्वं दृष्ट्वा तद् सम्यगेव इति लोकानां यः व्यवहारः तथा भवति तथैव अवगच्छेत्। किन्तु वस्तुतः व्यक्तौ अपि तत्तद् शब्दार्थप्रयोगस्य व्यभिचारः दृश्यते अनवस्थानात्, न तद् व्यक्तेर् अनवस्थानादिति। कुतः कारणं किं? व्यक्तेः भेदात्, व्यक्तेः अनन्दत्वात्, सर्वग्रहण असम्भवात्। सर्वेषां व्यक्तीनाम् एकत्र सम्भवो वा, एकत्र ग्रहणं भवति वा? न भवति। अतः व्यक्तेरसम्भवात् ग्रहणासम्भवात्, अतः सर्वग्रहणासम्भवात् शब्दार्थप्रयोगः व्यभिचरति। अनन्तरम् उदाहरणमस्ति कथं व्यभिचरति इति। प्रयोगस्य व्यभिचारः तत्र अग्रे दृश्यते। तदवस्थानात् यः गौः तिष्ठति इत्युक्ते एकैकं यदा प्रयोगं पश्यामः, गौः तिष्ठति इत्युक्ते एकः गौः तिष्ठति इत्यर्थः। किन्तु अनन्तरं मम गौः, तव गौः इति प्रयोगः अन्यत्र दृश्यते। अतः स एव गोशब्दः एकत्र एकस्मिन् अर्थे प्रयुक्तः, स एव अन्यत्रापि प्रयुक्तः इति वक्तुं न शक्यते। अत्र गौशब्दः प्रयुक्तः, अन्यत्र अन्यशब्दस्य प्रयोगः सम्भवः। यदा कुतः एकः गौशब्दः प्रयुक्तः तत्रैव समाप्तः, तत्रैव नष्टः, तस्य वाच्यार्थः पूर्णः जातः। ततः परम् अग्रे शब्दान्तरस्य प्रयोगं भवेत्। तथा प्रयोगः चेत् तथा सम्यक् इति वक्तुं शक्यते। पुनः पुनः पुस्तकं पुस्तकम् इत्युक्ते अनेकानि पुस्तकानि सन्ति इत्यर्थः स्यात्। अतः अनवस्थानात् व्यक्तेरनन्दत्वात् च व्यक्तीनां सर्वत्र एकत्र स्थितेरभावादेव शब्दार्थनिश्चयः न भवेत् इति स्थितिर् आपत्तिः। तस्मात् न व्यक्तिः पदार्थः। यथा यद् उक्तं पूर्वं तस्य निराकरणम् अग्रे अस्ति। अस्तु, यदि न व्यक्तिः पदार्थः, कथं तर्हि व्यक्तौ उपचारः इति? व्यक्तिः पदार्थः न, किन्तु व्यक्तौ शब्दप्रयोगः उपचारेण भवति, गौणप्रयोगेण भवति, अलङ्कारेण भवति। वस्तुतः अन्यत्र शब्दप्रयोगः, शब्दस्य अर्थः अन्यः, अत्र तु उपचारेण भवति। इत्युक्ते सिद्धान्तिनाम् अभिप्रायम् अन्ते एव स्पष्टी भविष्यति, ततः पूर्वं शास्त्रार्थः एव। इदानीं व्यक्तौ नास्ति इति वक्तव्यम् इत्यर्थः। जादौ वा आकृतौ वा अस्ति, अथवा सर्वं मिलित्वा अस्ति इति अन्ते चिन्तयामः। तत्तु इदानीं पूर्वमेव न उच्यते, अन्ते एव आकृति व्यक्तीनां स्पष्टता भवति। तत्र व्यभिचारः कुत्र इत्युक्ते वयमपि सर्वत्र एवं कुर्मः, अन्यशब्दस्य प्रयोगम् अन्यत्र कुर्मः। यथा शब्दः तथैव अर्थः अपि एकरूपेणैव गृह्यते इति कुत्रापि न दृश्यते।
साहित्यादि प्रयोगेषु तथा दृश्यते एव। अतः व्यक्तौ व्यभिचारः सर्वत्र दृश्यते इति उदाहरणम् अग्रिमसूत्रे। सहचरणस्थानतादर्थ्य वृत्तमानधारण सामीप्ययोगसाधनाधिपत्येभ्यः ब्राह्मणमञ्चकटराजसक्तुचन्दनगङ्गाशाटकान् पुरुषेषु असद्भावेऽपि तदुपचारः न पुरुषेषु शाटक अन्नपुरुषेषु सहचरण स्थान तादर्थ्य वृत्त मान धारण सामीप्य योग साधन अधिपत्ति एतत्पर्यन्तं 10 उदाहरणानि सन्ति। तेषां ब्राह्मण मंज कट राज सक्तु चंदन गंगा शाटक अन्नपुरुषेषु यथायथं प्रयोगः अतद्भावेऽपि तदुपचारः। तद्भावः शब्दार्थः तदा नास्ति, तथापि उपचारः भवति। एकैकं दृष्टान्तं पश्यामः। हन्ते यदुक्तम् अतद्भावेऽपि तदुपचारः इति वाक्यप्रयोगः, तेन पूर्वोक्तस्य निराकरणम्। यथा सहचरणात्, सहचरणं प्रथममस्ति। सहचरणात् यष्टिकां भोजय इत्युच्यते। यष्टिकां भोजय, यष्टिकां भोजय इति उक्तम्। यष्टिका इति का भवति? दण्डः भवति, दण्डः। यष्टिकां भोजय इत्युच्यते, किन्तु यष्टिकां कथं भोजयितुं शक्यते? न शक्यते। अतः यष्टिका सहचरितो वृद्धब्राह्मणः अभिधीयते। तत्र स वृद्धब्राह्मणः दृष्टः, यष्टिकया सह स वर्तते इति। ब्राह्मण नामग्रहणं समीचीनं न इति कृत्वा यष्टिकां भोजयति इत्युक्ते यष्टिकावान् ब्राह्मणः तं भोजय इत्यर्थः। इदानीं यष्टिका शब्द सहचारेण किम् अभवत्? ब्राह्मण भोजन विषये यष्टिका शब्द प्रयोगः। उद्देश्यः ब्राह्मण भोजनं, किन्तु शब्द प्रयोगः यष्टिकायाम् अस्ति। यष्टिका शब्दस्य अर्थः इदानीं यष्टिका वा ब्राह्मणो वा? ब्राह्मणः इति भवितव्यम्। तत्र एकः श्लोकः प्रसिद्धः, भवद्भिः श्रुतः स्यात्। एकः श्लोकः अस्ति यष्टिका विषये। कश्चन साधु ब्राह्मणः कुत्रापि भोजनार्थं गतः, श्राद्धादि भोजनार्थं गतः। स तत्र गत्वा अनन्तरं भोजनं समाप्य, वृद्धब्राह्मणः इति कारणतः तत्र भोजनं समाप्य तत्र उपविशति, किन्तु स न उपविशति, इतस्ततः गच्छन्नस्ति, किञ्चित् पश्यन्नस्ति, अन्वेषणं कुर्वन्नस्ति। तदा तत्रस्थाः पृच्छन्ति, किम् अन्विष्यमाणः इति पृच्छन्ति। ततः तेन उच्यते, या पाणिग्रहलालिता सुसरला तन्वी सुवंशोद्भव गौरी चारुमुखी मदन्तिकचरी नित्यं मदाज्ञाकरी सा केनाभिहृता तया विरहिता स्थातुं न शक्नोम्यहम्। एतावत्पर्यन्तं ब्राह्मणस्य वचनं, वृद्धब्राह्मणस्य। सर्वम् इदानीम् एवमेव अस्ति। या पाणिग्रहलालिता, पाणिग्रहेण तस्य प्रियाया भवति, प्रियायाः विषये उच्यते। या पाणिग्रहलालिता, पाणिग्रहेण लालिता, पालिता, परिपालिता, स्नेहेन परिपालिता। या पाणिग्रहलालिता सुसरला, अत्यन्त सुस्वभाववती, सुसरला। तन्वी, तन्वी इत्युक्ते सुन्दरी इत्यर्थः। तनुशरीरवती, सुन्दरी। तन्वी सुवंशोद्भवा, कुलीना भवति। मम प्रिया तु कुलीना भवति, प्रियायाः विशेषणम् एतत् सर्वं।
सा पाणिग्रहलालिता सुसरला तन्वी सुवंशोद्भवा एवमस्ति। अनन्तरं सन्निसु वंशोद्भवा गौरी गौरी वर्णेन गौरवर्ण गौरी गौरी चारुमुखी सुंदरमुखी गौरी चारुमुखी मदंतिक गौरी चारुमुखी मदंतिकचरी मम अंतिके नित्यं चरति इति। मम सहैव चरति, भार्या तु एवमेव भवति। मम अंतिकचरी नित्यं मदाज्ञाकरी, यद् मया आज्ञाप्यते सा तु अवश्यं सद् करोति। नित्यं मदाज्ञाकरी गौरी चारुमुखी मदंतिकचरी नित्यं मदाज्ञाकरी। इदानीं किम् अभवत् तस्याः? सा केनापि हृता, इदानीं सा केनापि हृदा अस्ति, अपहृता अस्ति। सा केनापि हृता, तया विरहितः अहं स्थातुं न शक्नोमि, जीवितुं न शक्नोमि, तावती प्रिया वर्तते, जीवितुं न शक्नोमि इति एवम् उच्यते तेन। अनन्तरं स पृच्छति, भिक्षो ते देहिता हृता, भिक्षो ते देहिता प्रिया पत्नी हृदा, केनापि हृदा वा इतः? न भिक्षो ते देहिता हृता नहीं, का कृता? प्राणप्रिया यष्टिका, प्राणप्रिया यष्टिका हृता इति। यद् पत्नी यत्किञ्चित् करोति तत्सर्वं यष्टिका अपि करोति इति अत्यन्त साम्येन श्लोकः रचितः। संस्कृतभाषायाम् एतत् सर्वं वर्तते, अतीव सुन्दरेण शार्दूलः विक्रीड्यते, एतत् सम्यक् रचितमस्ति। अतः यष्टिका विषये एतत् सर्वं वदति सः। अतः यष्टिकाया ये गुणाः यष्टिकायां सन्ति तत्सर्वं पत्न्यामपि अस्ति इति साधर्म्येण तथा उपमितम्। एतत् सर्वं पूर्वं साहित्ये किञ्चित् अधीतम्, अद्यत्वे प्रयोगः न भवति इति विस्मरति मध्ये मध्ये। किन्तु यष्टिका शब्दः अत्र एवमेव अस्ति, यष्टिकां भोजय इत्युक्ते तदैव स्मरणपदमागतम्। अस्तु, यष्टिका सहचरितो ब्राह्मणः अभिधीयते अत्र यष्टिकां भोजय इत्यनेन। अत्र शब्दप्रयोगः इदानीं शब्दप्रयोगः अन्यः, व्यङ्ग्यः शब्दप्रयोगः, अतः कथं ज्ञातुं शक्यते एवं सहचरण विषये। अनन्तरं स्थानात्, स्थानादिति द्वितीय उदाहरणं पश्यन्तु। तत्र क्रमेण उदाहरणम् अग्रे अस्ति। प्रथमं ब्राह्मणाः, अनन्तरं मञ्जा क्रोशन्ति इति। वस्तुतः मञ्जे स्थिताः पुरुषाः क्रोशन्ति, वाच्यार्थः मञ्चाः क्रोशन्ति इति, मञ्चः एव वाच्यार्थः, किन्तु लक्षितके तत्रस्थाः मञ्जस्थाः पुरुषाः। अत्र मञ्जशब्दप्रयोगेन पुरुषाः गृह्यन्ते चेत् व्यक्तौ वाक्यप्रयोगः इति कथं वक्तुं शक्यते? तदपि व्यभिचरितः इति एतत्तु जानीमः। अनन्तरं स्थानानन्तरं भवति तादर्थ्यात्। तादर्थ्ये तु कट उदाहरणं। तादर्थ्ये इत्युक्ते तदर्थं, तद् सिद्ध्यर्थं, कट सिद्ध्यर्थं तृणान् करोति, कटं करोति इति उच्यते। वस्तुतः कट निर्माणाय विशेषतृणानां संहरणं करोति। विशेषतृणानामेव अत्र एतत्तु सर्वं प्लास्टिक् द्वारा निर्मितं, किन्तु तृणैः कटः निर्मीयते। अतः कटनिर्माणार्थं तृणानां व्यूहनं करोति, संवरणं करोति। तृणानां संवरणं कृत्वा अनन्तरं कटनिर्माणं भवति। किन्तु तत्र किमुच्यते? अयं कटं करोति इत्युच्यते। वस्तुतः तृणसंहारः एव तत्र दृश्यते। तृणसंहारे कटं करोति इति प्रयोगः, तत्रापि अन्यत्र अन्यप्रयोगः इति। एवं वृत्त, तृतीयस्थाने वृत्तः।
वृत्त इति राजा वृत्तादेवं भवति यमो राजा कुबेरो राजा इत्युक्ते राजवद् कार्यं करोति इति यमः राजा इत्युच्यते वस्तुतः यमः राजा न किन्तु राजवत् कार्यं करोति कुबेरः अपि राजा न राजवत् कार्यं करोति इति अस्माकं राजा कुबेरः इत्युक्ते राजा तु अस्ति किन्तु स कुबेरवत् इत्यर्थः अत्र कुबेरः एव राजा भवति चेत् राजवत् कार्यं करोति इत्यर्थः अतः अन्यत्र अन्यशब्दप्रयोगः अत्रापि दृश्यते वृत्ते वृत्तानुसारेण अनन्तरं मान मान इति प्रमाणं भवति यथा सक्तवः सक्तु उदाहरणमस्ति सक्तु सक्तु इत्युक्ते गोधूमसक्तु इत्यादिकं भवति चूर्णिका गोधूमचूर्णं भवति यद् सक्तु इत्युच्यते यदि 1 किलो परिमित सक्तु इत्युक्ते किं सामान्येन उच्यते 1 किलो परिमित सत्तु अस्ति किन्तु सक्तु शब्दप्रयोगं विना एव 1 किलो इत्युच्यते अतः मानप्रयोगे मितस्य ग्रहणं भवति शब्दप्रयोगः मानप्रयोगः प्रमाणप्रयोगः 1 किलो इत्यादिकं पूर्वं तु अन्य मानानि आसन् किन्तु अद्यत्वे किलो इति भवति तो 1 किलो इत्युक्ते 1 किलो परिमित सक्तूनां नाम भवति तदेव तत्रापि अन्यत्र मानप्रयोगेण अन्यत्र भवति अनन्तरं धारणस्थाने अस्ति चन्दन धारणात् तुलया धृतं चन्दनं तुलाचन्दनम् इत्युच्यते तुलाचन्दनम् इत्युक्ते तुलया धृतं स्वीकृतं चन्दनं भवति तुलाचन्दनम् एवं मानस्यैव तत्र सम्बन्धः यथा चन्दनपात्रे पात्रस्य नाम भवति चन्दनपात्रमिति भवति अत्र चन्दनम् अस्ति चेत् तदनुसारेण भवति तत् परिमितमेव तेन नाम्ना भवति इत्यर्थः कदाचित् कोष्ठसंख्या अपि भवति प्रथम कोष्ठे यः अस्ति तम् आह्वय इति स्थाने प्रथमम् आह्वय इति वदामः किन्तु प्रथमम् आह्वय इत्यस्य को अर्थः प्रथम प्रकोष्ठे यः वर्तते तम् आह्वय इत्यर्थः एवमेव मानेन संख्यया च तादृशः प्रयोगः भवति तत्र व्यक्तौ नास्ति सामीप्यात् इति गंगा उदाहरणं गंगायां गावः चरन्ति अथवा गंगायां घोषः इति गंगायां घोषः इत्युक्ते गंगा शब्द प्रयोगः घोष शब्दार्थः गृह्यते अतः अन्यत्र अन्यशब्दप्रयोगः तत्रापि दृश्यते ध्वनि व्यभिचारस्थानं कुतः इत्युक्ते एतत् विस्तरेण किमुक्तं पूर्वपक्षिणापि विस्तरेण उक्तं एतत् सर्वं सङ्कल्य एकत्र उक्तः तदनुसारेण पूर्वपक्षिणा तु नव उदाहरणानि दत्तानि तत्र नवानि सन्ति अत्र तु 10 अस्ति एकाधिकम् एवमेव भवति धारणानन्तरं सामीप्यात् गंगायां घोषः इति अनन्तरं योगात् योगस्थाने अस्ति शाकटः इति न षटकः भवति शाटकः इति वदति साडी शाटकः इति अत्र शकटः इति अस्ति शाटकः वर्णेन शाटकः कृष्णः शाटिका इत्यपि भवति शाटकः इत्यपि भवति शाटिका वर्णेन कृष्णा अतः कृष्णम् आनय अथवा कृष्णाम् आनय इत्युक्ते कृष्णां धरामि इत्यस्य को अर्थः कृष्णा वर्णं धरामि इति न अर्थः कृष्णां शाटिकां धरामि इत्यर्थः अतः कृष्ण शुक्ल इत्यादि शब्दानां योगाद् तत्र नियत संबन्धाद् तत्र प्रयोगः दृश्यते इति एवं अनन्तरं साधनास्थाने अस्ति अन्नं प्राणाः इति
अन्नं प्राणाः इत्युक्ते वस्तुतः अन्नं प्राणाः अन्नानि प्राणाः न सन्ति, किन्तु प्राणरक्षायै अन्नस्य आवश्यकता अत्यन्तम् आवश्यकता अस्ति। अतः अन्नं विना प्राणानां रक्षणं न भवति, प्राणरक्षणं न भवति, जीवनं न भवति। अतः अन्नं प्राणाः इत्युच्यन्ते। तत्र साधनतमत्वात् इति वक्तुं शक्यते। एवमेव अन्ते आधिपत्यादिति अस्ति। आधिपत्य अधिपुरुषेषु अयं पुरुषः कुलम्, अयं पुरुषः कुलं। देवदत्तः कुलमित्युक्ते तस्मिन् कुले अधिपतिः देवदत्तः अस्ति। देवदत्तस्य श्रमेणैव कुलस्य जीवनं भवति इत्यर्थः। अतः देवदत्तः कुलमित्युच्यते। वस्तुतः देवदत्तः कुलं नास्ति, किन्तु देवदत्तेनैव कुलस्य रक्षणपोषणादिकं क्रियते इति कारणतः आधिपत्येन देवदत्तः कुलमित्युच्यते। एवमेव अन्यत्र शब्दप्रयोगः दृष्टः। अतद्भावेऽपि तदुपचारः, पुरुषेषु अतद्भावेऽपि तदुपचारः। अत्र किं वक्तव्यम्? व्यक्तौ शब्दप्रयोगः व्यभिचरते, सर्वत्र व्यभिचरति इति वक्तव्यम्। किमपि शब्दं ज्ञात्वा कुत्रापि प्रयोगः क्रियते, सामान्येन तथा अस्ति। यदि पुनः पुनः प्रयोगः क्रियते चेत् सर्वेषां परिचयः भवति, तथैव प्रचारः भवति। शब्दार्थं ज्ञात्वा न, एवमेव वक्तुं शक्यते इति। अतः व्यक्तौ शब्दार्थः नास्ति इति सिद्धान्तः। अनन्तरं पूर्वपक्षी उपतिष्ठते। आकृतिः तदपेक्षत्वात् सत्त्वव्यवस्थानसिद्धेः यदि व्यक्तिर्न अंगीक्रियते अस्तु तर्हि आकृतिः। द्वितीयं स्वीकुर्मः। व्यक्तेः इदानीं निराकरणं जातमित्यतः आकृतिं स्वीकृत्य उच्यते। आकृतिः, आकृतिवादिनः वदन्ति, एतेपि सन्ति आकृतिवादिनः, बौद्धाः एते सर्वे आकृतिवादिनः। तदपेक्षत्वात् सत्त्वव्यवस्थानसिद्धेः, सत्त्वस्य वस्तुनः व्यवस्थानसिद्धिः, निश्चयसिद्धिः कस्माद् भवति? आकृतेरेव भवति। आकृत्या एव व्यवस्थितिर्भवति। तत्तद् आकृतिं दृष्ट्वा तत्तद् नाम्ना तत्तद् सत्त्वानां व्यवहारः इति लोके सर्वत्र दृश्यते। मनुष्य आकृतिं दृष्ट्वा अयं मनुष्यः इति, पशोः आकृतिं दृष्ट्वा पशुरिति, पक्षिणः आकृतिं दृष्ट्वा पक्षी इत्यादिकं। तत्तद् वस्तूनां सत्त्वानां व्यवहारः आकृतिदृष्ट्या भवति। अतः तदपेक्षत्वात् सत्त्वव्यवस्थानसिद्धेः व्यवस्थार्थम् आकृतिरपेक्षणीय एव। अयं गौः, अयम् अश्वः इत्यादि व्यवहारे अतः आकृतिः शब्दार्थवाच्यः वाच्या भवेत् इति तत्र उच्यते। अनन्तरमपि पूर्वपक्षसूत्रमेव तस्य उदाहरणम्, आकृतेरुदाहरणम्। तत्र जातिरपि उच्यते। या आकृतिः न चेत् जातिमपि अङ्गीकुर्मः इति। व्यक्त्याकृतियुक्तेऽपि अप्रसङ्गात् प्रोक्षणादीनां मृद्गवके जातिः। प्रोक्षणादीनाम् इति दी ईकार दीर्घ षष्ठी बहुवचनमस्ति। प्रोक्षणादीनां मृद्गवकेऽपि जाति। यदि आकृतिमपि व्यक्तिमपि न अङ्गीकरोति, आकृतिमपि न अङ्गीकरोति, तर्हि जातिम् अङ्गीकुर्यात्।
जातिर्भवेत् व्यक्ति आकृति युक्ते अपि व्यक्ति आकृति युक्ते व्यक्तिरपि अस्ति आकृतिरपि अस्ति तदुक्ते अप्रसंगात् यदि न प्रसज्यते तद न अंगीक्रियते चेत् तद मास्तु इति यदि वदन्ति तथा प्रोक्षणादीनां मृद्गवे जातिः इत्युक्ते प्रोक्षणादि क्रिया या दृष्टा गां प्रोक्षय इति कर्मकाण्डे अस्ति चेत् गां प्रोक्षय गाम् आनय गां देहि इत्यादि प्रयोगः तत्र आकृतौ न भवति प्रोक्षणाति कुत्र भवति गवि एव भवति गां प्रोक्षय इत्युक्ते गवि एव भवति इत्यर्थः आकृतिस्तु अन्यत्रापि भवितुमर्हति यदा मृदा निर्मिता गौः तस्य मृद्गवके इति अस्ति मृदा निर्मिता गौः अथवा प्लास्टिक द्वारा निर्मिता गौः अन्यत् उपाय वस्तुना निर्मिता गौः भवति गौ आकृतिस्तु तत्र अस्ति किन्तु गौ आकृतिं दृष्ट्वा गां प्रोक्षय इत्यत्र आकृतिं न प्रोक्षयति मृद्गवादि आकृतौ प्रोक्षणं न भवति कुतः जाति युक्त गवि एव गोत्व जाति युक्त गवि एव तत्र प्रोक्षणं भवति इदानीं मृद् निर्मिता गौ या भवति गौ आकृतिस्तु तत्र अस्ति किन्तु गोत्वयुक्ता गौ न गोत्वयुक्ता नास्ति अतः तत्र मृत्वयुक्त मृतन्वित गौः सा अतः तत्र लक्षणं मृत् इत्येव भवति अथवा सुवर्ण गौः चन्दन गौः इत्यादिकं किन्तु तत्र गोत्वं नास्ति गोराकृतिरेव अस्ति तत्र प्रोक्षणादि क्रिया समीचीना न भवति यथा गौः न लभ्यते चेत् अन्यः विषयः किन्तु गां दृष्ट्वा गां प्रोक्षय गाम् आनय इत्युक्ते तत्र मृत् गवाम् आनयनादिकं न भवति इत्यर्थः अतः जातियुक्ता एव भवति मृदा निर्मिता गौः इति अतः तद्वयमपि एकत्र योजितम् आकृतौ वास्तु अथवा जातियुक्त आकृतियुक्त व्यक्तौ अस्तौ इति तत्र प्रयोगः तस्य सिद्धान्तसूत्रमस्ति न आकृतिव्यक्त्यपेक्षत्वात् जात्यभिव्यक्तेः तत्रापि सिद्धान्तिनां नकार एव निषेध एव न आकृति व्यक्ति अपेक्षत्वाद् जात्यभिव्यक्तेः जात्यभिव्यक्तिरित्युक्ते जातेरभिव्यक्तिः जातेरभिव्यक्तिः जात्यभिव्यक्तिः कथं भवति आकृति व्यक्तिः अपेक्ष्य भवति आकृति व्यक्ति अपेक्ष्य जात्यभिव्यक्ति आकृतिश्च व्यक्तिश्च आकृति व्यक्ति अपेक्ष्य भवति केवला जातिः कुत्रापि न दृष्टा अतः सिद्धान्तः अयमेव सिद्धान्तः जाति युक्त आकृति व्यक्तौ शब्दार्थ प्रयोगः केवला जाति कुत्रापि न दृष्टा इत्यतः अगृह्यमाणा व्यक्तौ जाति मात्रं शुद्धं कुत्रापि न दृश्यते आकृतिस्तु मध्ये भवति किन्तु यदि व्यक्तिर्नास्ति जातिग्रहणं नास्ति जातिग्रहणस्य आलम्बनं भवति व्यक्तिः अतः शब्दार्थः केन गृह्यते इत्युक्ते जाति विशिष्ट व्यक्तौ भवति इत्यर्थः जाति विशिष्ट व्यक्तौ मीमांसकानाम् अत्र विरोधः अस्ति मीमांसकाः वदन्ति जातेरेव ग्रहणमिति एते वदन्ति जाति विशिष्ट व्यक्तिग्रहणं शब्दार्थात् भवति गौः इत्युक्ते गोत्व जाति विशिष्ट गां जानीमः इति किन्तु मीमांसकाः वदन्ति तथा न
गोत्वजातिमेव जानाति अनन्तरं गोत्वजातेः व्यक्तौ उपचारः वस्तुतः शब्दार्थग्रहणं जातेरेव भवति कुतः एवं तैरुच्यते ते तु शब्दनित्यत्ववादिनः व्यक्तेः नाशः भवति किन्तु जातेः सामान्यस्य नाशः कदापि न इष्यते जातिवादिनाम् अतः एव शब्दार्थसम्बन्धः तत्र भवति एव जातिशब्दार्थसम्बन्धः सर्वदैव तिष्ठति नित्यं तिष्ठति यथा व्यक्तेरुत्पत्तिर्भवति तत्र जातेराविर्भावः अनन्तरं तत्र ज्ञानं भवति तद्दृष्ट्वा तज्ज्ञानं भवति इति तेषां व्यवस्था जातौ शब्दार्थव्यक्तिः अनन्तरम् उपचर्यते व्यक्तौ इति अतः व्यक्तिनाशेऽपि शब्दार्थनाशः न भवति इति तेषाम् अभिप्रायः तेनैव तदा गृह्यते ते किन्तु एतैस्तु जातिविशिष्ट व्यक्तौ एव शब्दार्थबुद्धिः शब्दार्थज्ञानम् इति अतः आकृति व्यक्ति अपेक्षत्वात् आकृति अपेक्षया व्यक्ति भवति तदपेक्षयाश्च जातेरभिव्यक्तिः इत्यतः तत्रैव ज्ञानम् जातिमात्रं शुद्धं कुत्रापि न गृह्यते अतः तस्मात् जातिमात्रे पदार्थज्ञानं न अपि तु जातिविशिष्टव्यक्तौ इति वक्तव्यम् इत्यर्थः अनन्तरं पदार्थः कुत्र इति अग्रिमसूत्रे स्पष्टमेव वक्ति व्यक्त्याकृतिजातयस्तु पदार्थः तत् निर्णयार्थमुच्यते व्यक्ति आकृति जातयः मिलित्वा एव पदार्थः जाति विशिष्ट व्यक्तिः व्यक्तेश्च निश्चयः आकृत्या भवति एवं जाति विशिष्ट व्यक्तिरेव पदार्थवाच्यः किन्तु आकृतिस्तु व्यक्ति निश्चयार्थं भवति इति तत्र दोषः नास्ति अतः व्यक्ति आकृति जातयस्तु पदार्थः सर्वे मिलित्वा भवति इति वक्तव्यम् अनन्तरं व्यक्तिः कः इत्युक्ते व्यक्तिः गुणविशेषाश्रयः मूर्तिः यदि एवं भवति चेत् व्यक्ति आकृति जातयः इति भेदेन मास्तु सर्वं मिलित्वा एकमेव भवेत् कुत्रचित् व्यक्तिरित्युच्यते कुत्रचित् जातिः कुत्रचित् आकृतिः इति भेदव्यवहारेण किं सर्वं मिलित्वा एकमेव अस्ति चेत् पदार्थः एकमेव भवति इति वक्तव्यं किन्तु तथा न अत्र व्यक्तेः लक्षणभेदात् आकृतेश्च लक्षणभेदात् जातेश्च लक्षणभेदात् त्रयमपि अस्ति किन्तु मिलित्वा भवति अतः प्रथमं व्यक्तेर्लक्षणं भवति व्यक्तिः गुणविशेषाश्रयः मूर्तिः व्यक्तिः गुणविशेषाश्रयः विशेषगुणस्य आश्रयः यः कोऽपि भवति स एव व्यक्तिः इत्युच्यते मूर्तिरित्युक्ते चेत् आकृतिः एकः आकृतिविशेषः एकः आकृतिविशेषः इदानीं गौः इति अस्ति तत्र शुक्ला गौ भवति कृष्णा गौ भवति कपिला गौ भवति शुक्ल गौः इत्युक्ते तस्यां गवि शुक्लत्व वर्णविशेषः अस्ति अत्र पश्यन्तु गुणविशेषः शुक्लत्व गुणविशेषः शुक्लगवि एव वर्तते गोत्वं तु सर्वास्वपि गोसु वर्तते किन्तु शुक्लत्वं तु शुक्लगवि एव तो गुणविशेषमाश्रित्य आकृतिविशेषनिश्चयः यदा भवति तथा व्यक्तिरित्युच्यते गुणविशेष एकैकस्यापि व्यक्तेः भेदः सर्वत्र अस्ति व्यक्तेः परस्परभेदः वर्तते एव तद् कथं गुणविशेषज्ञानात् भवति व्यक्तेर्भेदः अतः व्यक्तिः गुणविशेषाश्रयः मूर्तिः आकारः एत आकारविशेषः वर्तते इति वक्तव्यम् व्यज्यते इति व्यक्तिः इन्द्रियग्राह्यः न सर्वं द्रव्यं व्यक्तिः किन्तु यो गुणविशेषाणां स्पर्शादीनाम् अथवा गुरुत्वलघुत्ववर्णादीनां संस्काराणां च परिणाम आश्रयः यः दृश्यते विशेषरूपेण
सा एव व्यक्तिः भवति इति यथासम्भवं तत्र द्रव्यम् इत्यादि वक्तव्यम्। मूर्तिरित्युक्ते आकारविशेषः। आकारविशेषस्य साम्यता अस्ति, किन्तु तत्रापि गुणविशेषः योजनीयः। अनन्तरम् आकृतेः लक्षणम्। आकृतिः जातिलिङ्गाख्या। जातिलिङ्गाख्या इति समस्तपदम्। जातिर्लिङ्गानि च आख्यायन्ते सा जातिः यया सा जातिः यया जातिर्लिङ्गानि जातिः लिङ्गानि लक्षणानि च आख्यायन्ते कथ्यन्ते सा जातिः जातिलिङ्गाख्या आकृतिः। एवम् आकृतिर्विशेषणम् एवं भवति इति। अतः गो जात्याम् इयं गौः इति भवति। तत्र जाति निर्देशः कथम् इत्युक्ते गोत्वं तु आकृतिविशेषेण भवति। शासनादिमत्वं गोत्वमिति उक्तम्। यद्यपि शासनादिमत्वं गवि एव भवति, किन्तु तदापि आकृतिविशेषः तत्र योजनीयः। एवं गवां भेदः अपि तत्र उक्तः, अश्वेभ्यः भेदः अपि उक्तः, तस्याः जातेः ज्ञानमपि पृथक् भवति। एवं जातिलिङ्गाति विशिष्टा भवति आकृतिः। तत्र पुरुषलिङ्गेन पुरुषजातिर् ज्ञायते, स्त्रीलक्षणेन स्त्रीजातिर्ज्ञायते। तत्रापि पशुषु अपि एवं भवति एव। अतः एतत् सर्वम् आकृतेः विशेषः। अनन्तरम् अन्ते जातिलक्षणम्। समानप्रसवात्मिका जातिः। जातिं तु सदा जानीमः एव, स एव अर्थः। समानप्रसवात्मिका, समानज्ञानोत्पत्तिरूपा। प्रसवात्मिका इत्युक्ते ज्ञानोत्पत्तिरूपा या भवति सा जातिः। अनेकाः गावः सन्ति, तत्र सर्वत्र इयं गौः इयं गौः इयं गौः इति बुद्धिरुत्पद्यते। समानरूपा बुद्धिरुत्पद्यते। एवं यदि सा बुद्धिर्भवति समानप्रसवात्मिका इति समानज्ञानं भवति। इयमपि गौः इयमपि गौः इति एकत्र गोत्वबुद्धिः अनुस्यूता वर्तते। अतः अनेकेषु पदार्थेषु एकबुद्धि ग्राह्यता अस्ति चेत् सा कयापि जात्या भवति। समानता सामान्यम्। तद् मनुष्यान् दृष्ट्वा इमे मनुष्याः इति बुद्धिर्भवति। अनेकाः मनुष्याः सन्ति, तत्र मनुष्यत्वबुद्धिः एका भवति इति इमे मनुष्याः इति वदामः। एवमेव समानप्रसवात्मिका भवति जातिः। अस्यैव नाम सामान्यमित्यपि भवति। एतावत्पर्यन्तं द्वितीयाध्याय समाप्तिपर्यन्तं प्रमाणविचारः समाप्तः। प्रमाणपरीक्षा समाप्ता भवति। इतः परं प्रमेयपरीक्षा आरभ्यते तृतीयाध्यायात् आरभ्य। तत्तु वयम् आगामि सत्रे पश्यामः। इत्युक्ते अस्माकं कार्यशाला तु अद्यैव समाप्यते। अनन्तरकालशालायां यथा कार्यशाला भवति तथा अग्रे पश्यामः इति। तृतीयाध्याय आरभ्य पञ्चमाध्यायपर्यन्तम्। किन्तु अध्यायद्वये अपि प्रथमाध्याये न्यायशास्त्रस्य विषयाणां प्रमेयानां षोडशपदार्थानां सर्वेषां लक्षणादिकम् अभवत्। अतः न्यायशास्त्रस्य पदार्थानां ज्ञानं तु अभूतेव। इदानीं तद् सम्पन्नमस्ति, किन्तु तत्र लक्षणानि यानि उक्तानि प्रथमाध्याये द्वितीयाहङ्निके, तस्य परीक्षा इदानीं कर्तव्या भवति।
परीक्षा तर्कविचारेण कर्तव्या भवति। सा तु अवशिष्यते तृतीय अध्याये चतुर्थाध्याये एतत् सर्वम् अनन्तरं पश्यामः। एतावदेव। वस्तुतः सिद्धान्तप्रतिपादनं तु पूर्वमेव अभवत्, मध्ये मध्ये परीक्षादृष्ट्या तत् भवति। किन्तु यदा आत्मादिपरीक्षा अस्ति, आत्मनः अस्तित्वं वयं सामान्येन न जानीमः। सर्वेपि वादिनः आत्मानमेव ज्ञातुमिच्छन्ति, आत्मनः स्वरूपं। तद् कथं ज्ञातव्यमिति तर्कैरत्र उपस्थाप्यते। तत्सर्वं तृतीय अध्याये अस्ति। तद् पठन्तु। अनन्तरं स्वयमेव यदि व्याख्यानादिकं लभ्यते चेत् स्वयमपि पठितुम् इच्छन्ति चेत् पठितुं शक्यते। तथापि तत् पाठः भवति चेत् सम्यगेव अभ्यासः करणीयः। यदि न्यायशास्त्रस्य अधिकं ज्ञानमिच्छन्ति चेत्, स्पष्टतया ज्ञानमिच्छन्ति चेत् व्याख्यानं स्वीकृत्य पुनः अभ्यासः करणीयः। एवमेव अत्र कार्यशालायां यत्किञ्चित् अधीतं तस्यापि अभ्यासः करणीयः। इदानीं तत्सर्वं रेकार्ड् मध्ये यूट्यूब् मध्ये अस्ति। तत् पुनः पुनः श्रुत्वा यदि टिप्पण्यादिकं लिखन्ति चेत् सम्यक् भवति, तत्र स्पष्टता भवति। अभ्यासः न भवति चेत् सामान्यव्यवहारे एतत् सर्वं नास्ति, वयं तदा प्रयोगं न कुर्मः इत्यतः सर्वं नष्टं भवति। अतः विचारः कर्तव्यः, पुनः पुनः श्रुत्वा विचारः कर्तव्यः इति। एवं अस्माकं तु तत्र वाट्सप् मध्ये अपि दर्शनशास्त्रविचारः संस्कृतभाषया इदानीं प्रचलति। यदि इच्छन्ति चेत् तत्रापि अग्रे कर्तुं शक्नुमः। इदानीं तु वेदान्तदर्शनस्य विचारः, संक्षेपविचारः तत्र प्रचलति। दर्शनशास्त्र वाट्सप् ग्रूप् अस्ति अस्माकं आदिशङ्करब्रह्मविद्यापीठ नाम्ना, तदेव नाम अस्ति, दर्शनशास्त्रपरिचयः इति। तद् ग्रूप् मध्ये योजयन्ति चेत् सम्यक् भवति। यदि इच्छन्ति चेत् दूरसङ्ख्या एतैः सह संवादं कृत्वा योजयन्ति चेत् सम्यक् भवति। तत्र इतः परं इतः षष्ठी कार्यशाला इति अस्माकं साङ्ख्यदर्शन इत्यारभ्य, न योगदर्शन, साङ्ख्यदर्शन, अनन्तरं मीमांसादर्शन, वैशेषिकदर्शनस्य द्वयं षष्ठी भवति। ॐ पूर्णमतः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ॐ।